नमो नमः। सर्वेषामपि संस्कृत अनुरागिणां संस्कृतज्ञानां कृते महाशिवरात्रि पर्वणः शुभकामनाः। महाशिवरात्रि उत्सवस्य आचरणं जनाः किमर्थं कुर्वन्ति इत्यत्र एका पुराणसम्बद्ध कथा वर्तते। यदा समुद्रमथनकाले कालकूट विषः समुत्पन्नः, तं विषं भगवान् शिवः कंठे धृतवान्। कालकूट विषः एतावान् शक्तिशाली आसीत् शिवस्य कंठे वेदना आरब्धा, कंठः नीलः अपि जातः। तदा आरात्रं जागरणं यदि करोति, जागृतः भवति, तदा विषस्य प्रभावः शरीरे न भवति इति ज्ञातः शिवः जागरणं आरब्धवान्। तं जागरयितुं देवताः यथासंभवं नृत्यगीतादिकं आरब्धवन्तः, नृत्यं नर्तितवन्तः, यथा गीतं गीतवन्तः, एवं क्रमेण यथासंभवं प्रयत्नं कृतवन्तः। तन्माध्यमेन भगवान् शिवः विषस्य प्रभावं जागृतः भूत्वा विषस्य प्रभावं सोढुं शक्तवान् इति वयं पुराणसम्बद्धकथामाध्यमेन जानीमः। तथा च भूलोके अपि शिवरात्रि उत्सवस्य आचरणं भवति, वैज्ञानिककारणमपि अस्ति। यथा वर्षे एकस्मिन् दिने निराहारः भूत्वा जागरणम् अपि करोति, बहुविधरोगाः दूरीभवन्ति इति वयं वैज्ञानिककारणमपि तत्र पश्यामः। अतः सर्वस्यापि उत्सवस्य महत्त्वं यदि ज्ञात्वा तस्य आचरणं कुर्मः, सः उत्सवः सार्थकः भवति। भवतां परिवारस्यापि कृते शिवरात्रिमहोत्सवः मङ्गलम् आतनोतु इति वयम् आशास्महे। पुनरेकवारं भवतां कृते महाशिवरात्रि उत्सवस्य शुभकामनाम् उक्त्वा अत्रैव विरमामः। धन्यवादः।